श्रीयमराज स्तोत्रम्। ऋषिपुत्र उवाच त्वं धाता च विधाता च श्राद्धे चैव हि दृश्यसे। पितॄणां परमो देवश्चतुष्पाद नमोऽस्तु ते। कालज्ञस्य कृतज्ञस्य सत्यवादी दृढव्रतः। प्रेतनाथ महाभाग धर्मराज नमोऽस्तु ते। कर्मकारेता चैव भूतभव्य भवत्प्रभु। पावको मोहनश्चैव संक्षेपो विस्तरस्तथा। दण्डपाणे विरूपाक्ष पाशहस्त नमोऽस्तु ते। आदित्यसदृशाकार सर्वजीवहर प्रभु। कृष्णवर्णदुराधर्ष तैलरूप नमोऽस्तु ते। मार्तण्ड सदृश श्रीमन् मार्तण्ड सदृश द्युतिः। हव्यकव्यवहस्त्वं हि प्रभ विष्णु नमोऽस्तु ते। पापहन्ता व्रते श्राद्धे नित्ययुक्तो महातपा। एकदृक् बहुदृक् भूत्वा कालमृत्यु नमोऽस्तु ते। क्वचित् दण्डे क्वचिन्मुण्डे क्वचित् कालो दुरासदः। क्वचित् बालः क्वचित् वृद्धः क्वचित् रौद्रो नमोऽस्तु ते। त्वया विराजितो लोकः शासितो धर्महेतुना। प्रत्यक्षं दृश्यते देव त्वं विना न च सिद्ध्यति। देवानां परमो देवस्तपसां परमं तपः। जपानां परमं जप्यं ततश्चान्यो न दृश्यते। ऋषयो वा तथा क्रुद्धा हतबन्धुः सुहृज्जना। पतिव्रतास्तु या नार्यो दुःखितास्तवसे स्थिता। न त्वं शक्तयः स्थानात् पातनाय कदाचन। तस्मात् त्वं सर्वदेवेषु चैको धर्मभृताम्बरः। कृतज्ञः सत्यवादी च सर्वभूतहिते रतः। श्रीविष्णु विजय स्तोत्रम्। देवा ऊचुः नतास्म विष्णुं जगदादिभूतं। सुरासुरेन्द्रं जगतां प्रपालकं। यन्नाभिपदमात् किल पद्मयोनिर्बभूव तं वै शरणं गता स्मः। नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे। नमः प्रकूर्मस्य नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते छत्रविनाशनाय रामाय रामाय दशास्य नाशिने। प्रलम्बहन्त्रे क्षितिवाससे नमो। नमोऽस्तु बुद्धाय च दैत्यमोहिने। म्लेच्छान्तकायापि च कल्किनाम्ने। नमः पुनः क्रोडवपुर्धराय। जगद्धितार्थं च युगे युगे भवान् बिभर्ति रूपं त्वत्सुराभवाय। निषूदितोऽयं ह्यधुना किल त्वया दैत्यो हिरण्याक् इति प्रगल्भः। यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलयाचैव तिरस्सकार। स वै त्वया देवहितार्थमेव निपातितो देवधर प्रसीद। त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव। पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि। त्वमेव कालाग्निहरस्य भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले। अतो भवानेव च विश्वकारण। न ते परं जीवमजीवमीश यत्किञ्च भूतं च भविष्यरूपं। प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं। न भाति विश्वं त्वदृते च किञ्चित्। अस्तीति नास्तीति च भेदनिष्ठं। त्वय्यैव भातं सदसत्स्वरूपं। ततो भवन्तं कथमोऽपि देव न ज्ञातुर्महद्भिः पक्वबुद्धि
ऋते भवत्पादपरायणं जनं तेना गता स्म शरणं शरण्यं। व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवौकशः तुष्टोमि देवा भद्रं वो युष्मत्स्तोत्रेण साम्प्रतं य इदं पठेद् भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवास्त्रिषु लोकेषु किञ्चन। गवां सत्सहस्रस्य सम्यक् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनात् श्रवणान् नरः। सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति। श्रीमहाविष्णुस्तोत्रम्। सूत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं। स्तोत्रेण तुष्टुर्भक्त्या गद्गदस्वरसत्कृताः देवा ऊचुः जय विष्णु रमेशाद्य महापुरुषपूर्वज। दैत्यारे कामजनक सर्वकामफलप्रद महावराह गोविन्द महायज्ञस्वरूपक। महाविष्णु ध्रुवेशाद्य जगद उत्पत्ति कारण। मत्स्यावतारे वेदानाम् उद्धाराधार रूपक। सत्यव्रतधराधीश मत्स्य रूपाय ते नमः। जया कोपार दैत्यारे सूर्यकार्य समर्पक। अमृताप्तिकरेशान कूर्म रूपाय ते नमः। जयाति दैत्यनाशार्धम् आदिशूकर रूपधृक्। मह्योद्धार कृतोद्योग कूलरूपाय ते नमः। नारसिंहं वपुः कृत्वा महादैत्यं ददारयः। करजैर्वरदृप्ताङ्गं तस्मै श्रीहरये नमः। वामनं रूपमास्थाय त्रैलोक्यैश्वर्यमोहितं बलिं सञ्चलयामास तस्मै वामनरूपिणे। दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः। दुष्टराक्षसपौलस्य शिरच्छेदपटेयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च। कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तां महिं योषा उञ्जहार महाविभुः। धर्मं संस्थापयामास पापं कृत्वा सुदूरतः। तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो। दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः। मलेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः। दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत्। जय भक्त्यार्दिनाशाय धृतं नारीजलात्मसु रूपं तेन त्वया देव कोऽन्यस्तत्तु दयानिधिः। इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभाः। तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः। श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथा। भवतां नाशिष्यामि दुःखं परमदुःसहं
वृणुध्वं च वरं मत्तु देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः यः एतत् पठति स्तोत्रं कल्योत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पर्शेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामेतद्गृहं सुरा नोपसर्गा न वेताला निग्रहा ब्रह्मराक्षसाः न रोगा वातिका पैताः श्लेष्मसम्भव विनस्तथा नाकालमरणं तस्य कदापि न भविष्यति सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहे यः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनात् नृणां भुक्तिमुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयं नाशयामि न सन्देहश्चात्र कारुणिरेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्वृषा त्वं धाता च विधाता च श्राद्धे चैव हि दृश्यसे पितॄणां परमो देवश्चतुष्पाद नमोऽस्तु ते कालज्ञस्य कृतज्ञस्य सत्यवादी दृढव्रतः प्रेतनाथ महाभाग धर्मराज नमोऽस्तु ते कर्मकारेता चैव भूतभव्यभवत्प्रभो पावको मोहनश्चैव संक्षेपो विस्तरस्तथा दण्डपाणे विरूपाक्ष पाशहस्त नमोऽस्तु ते आदित्यसदृशाकार सर्वजीवहर प्रभो कृष्णवर्णदुराधर्ष तैलरूप नमोऽस्तु ते मार्तण्डसदृश श्रीमन् मार्तण्डसदृशद्युतिः हव्यकव्यवहस्त्वं हि प्रभ विष्णु नमोऽस्तु ते पापहन्ता व्रते श्राद्धे नित्ययुक्तो महातपा एकदृक् बहुदृक् भूत्वा कालमृत्यो नमोऽस्तु ते क्वचित् दण्डे क्वचिन्मुण्डे क्वचित् कालो दुरासदः क्वचित् बालः क्वचित् वृद्धः क्वचित् रौद्रो नमोऽस्तु ते त्वया विराजितो लोकः शासितो धर्महेतुना प्रत्यक्षं दृश्यते देव त्वं विना न च सिद्ध्यति देवानां परमो देवस्तपसां परमं तपः जपानां परमं जप्यं ततश्चान्यो न दृश्यते ऋषयो वा तथा क्रुद्धा हतबन्धुः सुहृज्जना पतिव्रतास्तु या नार्यो दुःखितास्तवसे स्थिता न त्वं शक्तयः स्थानात् पातनाय कदाचन तस्मात् त्वं सर्वदेवेषु चैको धर्मभृताम्बरः कृतज्ञः सत्यवादी च सर्वभूतहिते रतः श्रीविष्णु विजय स्तोत्रम् देवा ऊचुः नतास्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपदमात् किल पद्मयोनिर्बभूव तं वै शरणं गता स्मः नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकूर्मस्य नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः नमोऽस्तु ते छत्रविनाशनाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे क्षितिवाससे नमो नमोऽस्तु बुद्धाय च दैत्यमोहिने म्लेच्छान्तकायापि च कल्किनाम्ने नमः पुनः क्रोडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् बिभर्ति रूपं त्वत्सुराभवाय
निषूदितोऽयं ह्यधुना किल त्वया दैत्यो हिरण्याक् इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलयात्यैव तिरस्कार स वै त्वया देवहितार्थमेव निपातितो देवधर प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालाग्निहरस्य भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परं जीवमजीवमीश यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वदृते च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्यैव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुर्महद्विपक्वबुद्धि ऋते भवत्पादपरायणं जनं तेनागतास्मा शरणं शरण्यं व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवौकशः तुष्टोमि देवा भद्रं वो युष्मत्स्तोत्रेण साम्प्रतं य इदं पठेद्भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवास्त्रिषु लोकेषु किञ्चन गवां सत्सहस्रस्य सम्यक् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनात् श्रवणान् नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति। श्रीमहाविष्णुस्तोत्रम् सूत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं स्तोत्रेण तुष्टुवुर्भक्त्या गदगदस्वरसत्कृताः देवा ऊचुः जय विष्णु रमेशाद्य महापुरुषपूर्वज दैत्यारे कामजनक सर्वकामफलप्रदा महावराह गोविन्द महायज्ञस्वरूपका महाविष्णु ध्रुवेशाद्य जगद उत्पत्तिकारणा मत्स्यावतारे वेदानाम् उद्धाराधाररूपका सत्यव्रतधराधीश मत्स्यरूपाय ते नमः जया कोपार दैत्यारे सूर्यकार्यसमर्पका अमृताप्तिकरेशान कूर्मरूपाय ते नमः जयातिदैत्यनाशार्धम् आदिशूकररूपधृक् मह्योद्धारकृतोद्योग कूलरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृक्ताङ्गं तस्मै श्रीहरये नमः वामनं रूपमास्थाय त्रैलोक्यैश्वर्यमोहितं बलिं सञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्य शिरच्छेदपटेयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तां महिं योषा उञ्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय
पशुहिंसानिवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः। म्लेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः। दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्दिनाशाय धृतं नारीजलात्मसु रूपं तेन त्वया देव कोऽन्यस्तत्तु दयानिधिः। इत्येवं देवदेवेशां स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः। श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथा भवतां नाशिष्यामि दुःखं परमदुःसहं वृणुध्वं च वरं मत्तु देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः। यः एतत् पठति स्तोत्रं कल्योत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पर्शेत् कदा। अलक्ष्मीः कालकर्णी च नाक्रामेतद्गृहं सुरा नोपसर्गा न वेताला निग्रहा ब्रह्मराक्षसाः न रोगा वातिका पैताः श्लेष्मसम्भव विनस्तथा नाकालमरणं तस्य कदापि न भविष्यति। सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहे यः स्तोत्रपाठकः। किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनात् नृणां भुक्तिमुक्ति न दूरतः। देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयं नाशयामि न सन्देहश्चात्र कारुणिरेव च। एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्वृषा। त्वं धाता च विधाता च श्राद्धे चैव हि दृश्यसे पितॄणां परमो देवश्चतुष्पादनमोऽस्तु ते। कालज्ञस्य कृतज्ञस्य सत्यवादी दृढव्रतः प्रेतनाथ महाभाग धर्मराज नमोऽस्तु ते। कर्मकारेता चैव भूतभव्यभवत्प्रभो पावको मोहनश्चैव संक्षेपो विस्तरस्तथा दण्डपाणे विरूपाक्ष पाशहस्त नमोऽस्तु ते। आदित्यसदृशाकार सर्वजीवहर प्रभो कृष्णवर्णदुराधर्ष तैलरूप नमोऽस्तु ते। मार्तण्डसदृश श्रीमन् मार्तण्डसदृशद्युतिः हव्यकव्यवहस्त्वं हि प्रभविष्णु नमोऽस्तु ते। पापहन्ता व्रते श्राद्धे नित्ययुक्तो महातपा एकदृक् बहुदृक् भूत्वा कालमृत्यो नमोऽस्तु ते। क्वचित् दण्डे क्वचिन्मुण्डे क्वचित् कालो दुरासदः क्वचित् बालः क्वचित् वृद्धः क्वचित् रौद्रो नमोऽस्तु ते। त्वया विराजितो लोकः शासितो धर्महेतुना प्रत्यक्षं दृश्यते देव त्वं विना न च सिद्ध्यति। देवानां परमो देवस्तपसां परमं तपः जपानां परमं जप्यं ततश्चान्यो न दृश्यते। ऋषयो वा तथा क्रुद्धा हतबन्धुः सुहृज्जना पतिव्रतास्तु या नार्यो दुःखितास्तवसे स्थिता। न त्वं शक्तयः स्थानात् पातनाय कदाचन
तस्मात् त्वं सर्वदेवेषु चैको धर्मभृताम्बरः कृतज्ञः सत्यवादी च सर्वभूतहिते रतः। श्री विष्णु विजय स्तोत्रम्। देवा ऊचुः नतास्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपदमात् किल पद्मयोनिर्बभूव तं वै शरणं गता स्मः। नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकूर्मस्य नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते छत्रविनाशनाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे क्षितिवाससे नमो। नमोऽस्तु बुद्धाय च दैत्यमोहिने म्लेच्छान्तकायापि च कल्किनाम्ने नमः पुनः क्रोडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् बिभर्तिरूपं त्वत्सुराभवाय निषूदितोऽयं ह्यधुना किल त्वया दैत्यो हिरण्याक् इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलयात्यैव तिरस्कार स वै त्वया देवहितार्थमेव निपातितो देवधर प्रसीद। त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालाग्निहरस्य भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परं जीवमजीवमीश यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वदृते च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्यैव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुर्महद्विपक्वबुद्धि ऋते भवत्पादपरायणं जनं तेनागतास्मा शरणं शरण्यं। व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवौकशः तुष्टोमि देवा भद्रं वो युष्मत्स्तोत्रेण साम्प्रतं य इदं पठेद्भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवास्त्रिषु लोकेषु किञ्चन गवां सत्सहस्रस्य सम्यक् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनात् श्रवणान् नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति। श्री महाविष्णु स्तोत्रम्। सूत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं स्तोत्रेण तुष्टुर्भक्त्या गदगदस्वरसत्कृताः देवा ऊचुः जय विष्णु रमेशाद्य महापुरुषपूर्वज दैत्यारे कामजनक सर्वकामफलप्रदा महावराह गोविन्द महायज्ञस्वरूपका महाविष्णु ध्रुवेशाद्य जगद उत्पत्ति कारणा मत्स्यावतारे वेदानाम् उद्धाराधार रूपका सत्यव्रतधराधीश मत्स्य रूपाय ते नमः जया कोपार दैत्यारे सूर्यकार्य समर्पका अमृताप्ति करेशान कूर्म रूपाय ते नमः जयाति दैत्यनाशार्धम्
आदिशूकररूपधृक् मह्योद्धारकृतोद्योग कूलरूपाय ते नमः। नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृक्ताङ्गं तस्मै श्रीहरये नमः। वामनं रूपमास्थाय त्रैलोक्यैश्वर्यमोहितं बलिं सञ्चालयामास तस्मै वामनरूपिणे। दुष्टशत्रुविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः। दुष्टराक्षसपौलस्य शिरच्छेदपटेयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च। कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तां महिं योषा उञ्जहार महाविभुः। धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो। दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधो योऽसौ तस्मै देवाय ते नमः। मलेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः। दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत्। जय भक्त्यार्दिनाशाय धृतं नारीजलात्मसु रूपं तेन त्वया देव कोऽन्यस्तत्तु दयानिधिः। इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभाः। तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः। श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथा भवतां नाशिष्यामि दुःखं परमदुःसहं। वृणुध्वं च वरं मत्तो देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः। यः एतत् पठति स्तोत्रं कल्योत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पर्शेत् कदा। अलक्ष्मीः कालकर्णी च नाक्रामेतद्गृहं सुरा नोपसर्गा न वेताला निग्रहा ब्रह्मराक्षसाः न रोगा वातिका पैताः श्लेष्मसम्भव विनस्तथा नाकालमरणं तस्य कदापि न भविष्यति। सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहे यः स्तोत्रपाठकः। किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनात् नृणां भुक्तिमुक्ति न दूरतः। देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयं नाशयामि न सन्देहश्चात्र कारुणिरेव च। एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्वृषाक। त्वं धाता च विधाता च श्राद्धे चैव हि दृश्यसे पितॄणां परमो देवश्चतुष्पाद नमोऽस्तु ते। कालज्ञस्य कृतज्ञस्य सत्यवादी दृढव्रतः प्रेतनाथ महाभाग धर्मराज नमोऽस्तु ते। कर्मकारेता चैव भूतभव्यभवत्प्रभो पावको मोहनश्चैव संक्षेपो विस्तरस्तथा दण्डपाणे विरूपाक्ष पाशहस्त नमोऽस्तु ते।
आदित्य सदृशाकार सर्वजीवहर प्रभु कृष्ण वर्ण दुराधर्ष तैल रूप नमोस्तुते मार्तंड सदृश श्रीमन् मार्तंड सदृश द्युतिः हव्य कव्य वहस्त्वं हि प्रभ विष्णु नमोस्तुते पापहंता व्रते श्राद्धे नित्ययुक्तो महातपा एकदृक् बहुदृक् भूत्वा काल मृत्यु नमोस्तुते क्वचित् दंडे क्वचिन्मुंडे क्वचित् कालो दुरासदः क्वचित् बालः क्वचित् वृद्धः क्वचित् रौद्रो नमोस्तुते त्वया विराजितो लोकः शासितो धर्महेतुना प्रत्यक्षं दृश्यते देव त्वं विना न च सिद्ध्यति देवानां परमो देवस्तपसां परमं तपः जपानां परमं जप्यं ततश्चान्यो न दृश्यते ऋषयो वा तथा क्रुद्धा हतबन्धुः सुहृज्जना पतिव्रतास्तु या नार्यो दुःखितास्तवसे स्थिता न त्वं शक्तयः स्थानात् पातनाय कदाचन तस्मात् त्वं सर्वदेवेषु चैको धर्मभृताम्बरः कृतज्ञः सत्यवादी च सर्वभूतहिते रतः। श्री विष्णु विजय स्तोत्रम्। देवा ऊचुः नतास्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपदमात् किल पद्मयोनिर्बभूव तं वै शरणं गता स्मः। नमो नमो मत्स्यवपुर्धराय नमोस्तुते कच्छपरूपधारिणे नमः प्रकूर्मस्य नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोस्तुते छत्रविनाशनाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे क्षितिवाससे नमो नमोस्तु बुद्धाय च दैत्यमोहिने म्लेच्छान्तकायापि च कल्किनाम्ने नमः पुनः क्रोडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् बिभर्ति रूपं त्वत्सुराभवाय निषूदितोऽयं ह्यधुना किल त्वया दैत्यो हिरण्याक् इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरस्सकार स वै त्वया देवहितार्थमेव निपातितो देवधर प्रसीद त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मेण रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालाग्निहरस्य भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण न ते परं जीवमजीवमीश यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वदृते च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्येव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुर्महद्विपक्वबुद्धि ऋते भवत्पादपरायणं जनं तेना गतास्मा शरणं शरण्यं व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवौकशः तुष्टोमि देवा भद्रम्बो युष्मत्स्तोत्रेण साम्प्रतं य इदं पठेद्भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवास्त्रिषु लोकेषु किञ्चन गवां सत्सहस्रस्य सम्यक् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनात् श्रवणान् नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम्
अतः परं महाज्ञानं न भूतं न भविष्यति। श्री महाविष्णुस्तोत्रम्। सूत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं स्तोत्रेण तुष्टुवुर्भक्त्या गदगदस्वरसत्कृताः देवा ऊचुः जय विष्णु रमेशाद्य महापुरुषपूर्वज दैत्यारे कामजनक सर्वकामफलप्रदा महावराह गोविन्द महायज्ञस्वरूपका महाविष्णु ध्रुवेशाद्य जगद उत्पत्तिकारणा मत्स्यावतारे वेदानाम् उद्धाराधाररूपका सत्यव्रतधराधीश मत्स्यरूपाय ते नमः जया कोपार दैत्यारे सूर्यकार्यसमर्पक अमृताप्तिकरेशान कूर्मरूपाय ते नमः जयातिदैत्यनाशार्धम् आदिशूकररूपधृक् मह्योद्धारकृतोद्योग कूलरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृप्ताङ्गं तस्मै श्रीहरये नमः वामनं रूपमास्थाय त्रैलोक्यैश्वर्यमोहितं बलिं सञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रुविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलश्च शिरच्छेदपटेयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यैश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तां महिं योषा उञ्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभु दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधौ योऽसौ तस्मै देवाय ते नमः मलेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्दिनाशाय धृतं नारीजलात्मसु रूपं तेन त्वया देव कोऽन्यस्तत्तु दयानिधिः इत्येवं देवदेवेशं स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथा भवतां नाशिष्यामि दुःखं परमदुःसहं वृणुध्वं च वरं मत्तो देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः यः एतत् पठति स्तोत्रं कल्योत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पर्शेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामेतद्गृहं सुरा नोपसर्गा न वेताला निग्रहा ब्रह्मराक्षसाः न रोगा वातिकापैताः श्लेष्मसम्भव विनस्तथा नाकालमरणं तस्य कदापि न भविष्यति सन्ततिश्चिरकालस्था
भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहे यः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनात् नृणां भुक्ति मुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयं नाशयामि न सन्देहश्चात्र कारुणिरेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्वृषा कपिं त्वं धाता च विधाता च श्राद्धे चैव हि दृश्यसे पितॄणां परमो देवश्चतुष्पाद नमोऽस्तु ते कालज्ञस्य कृतज्ञस्य सत्यवादी दृढव्रतः प्रेतनाथ महाभाग धर्मराज नमोऽस्तु ते कर्मकारेता चैव भूतभव्यभवत्प्रभु पावको मोहनश्चैव संक्षेपो विस्तरस्तथा दण्डपाणे विरूपाक्ष पाशहस्त नमोऽस्तु ते आदित्यसदृशाकार सर्वजीवहर प्रभु कृष्णवर्णदुराधर्ष तैलरूप नमोऽस्तु ते मार्तण्ड सदृश श्रीमन् मार्तण्ड सदृश द्युतिः हव्यकव्यवहस्त्वं हि प्रभ विष्णु नमोऽस्तु ते पापहन्ता व्रते श्राद्धे नित्ययुक्तो महातपा एकदृक् बहुदृक् भूत्वा कालमृत्यु नमोऽस्तु ते क्वचित् दण्डे क्वचिन्मुण्डे क्वचित् कालो दुरासदः क्वचित् बालः क्वचित् वृद्धः क्वचित् रौद्रो नमोऽस्तु ते त्वया विराजितो लोकः शासितो धर्महेतुना प्रत्यक्षं दृश्यते देव त्वं विना न च सिद्ध्यति देवानां परमो देवस्तपसां परमं तपः जपानां परमं जप्यं ततश्चान्यो न दृश्यते ऋषयो वा तथा क्रुद्धा हतबन्धुः पतिव्रतास्तु या नार्यो दुःखितास्तवसे स्थिता न त्वं शक्तयः स्थानात् पातनाय कदाचन तस्मात् त्वं सर्वदेवेषु चैको धर्मभृताम्बरः कृतज्ञः सत्यवादी च सर्वभूतहिते रतः। श्री विष्णु विजय स्तोत्रम्। देवा ऊचुः नतास्म विष्णुं जगदादिभूतं सुरासुरेन्द्रं जगतां प्रपालकं यन्नाभिपदमात् किल पद्मयोनिर्बभूव तं वै शरणं गता स्मः। नमो नमो मत्स्यवपुर्धराय नमोऽस्तु ते कच्छपरूपधारिणे नमः प्रकूर्मस्य नृसिंहरूपिणे तथा पुनर्वामनरूपिणे नमः। नमोऽस्तु ते छत्रविनाशनाय रामाय रामाय दशास्य नाशिने प्रलम्बहन्त्रे क्षितिवाससे नमो। नमोऽस्तु बुद्धाय च दैत्यमोहिने म्लेच्छान्तकायापि च कल्किनाम्ने नमः। पुनः क्रोडवपुर्धराय जगद्धितार्थं च युगे युगे भवान् बिभर्ति रूपं त्वत्सुराभवाय निषूदितोऽयं ह्यधुना किल त्वया दैत्यो हिरण्याक् इति प्रगल्भः यश्चेन्द्रमुख्यान् किल लोकपालान् संहेलया चैव तिरस्सकार स वै त्वया देवहितार्थमेव निपातितो देवधर प्रसीद। त्वमस्य विश्वस्य विसर्गकर्ता ब्राह्मणेन रूपेण च देवदेव पाता त्वमेवास्य युगे युगे च रूपाणि धत्से सुमनोहराणि त्वमेव कालाग्निहरस्य भूत्वा विश्वं क्षयं नेष्यसि चान्तकाले अतो भवानेव च विश्वकारण
न ते परं जीवमजीवमीश यत्किञ्च भूतं च भविष्यरूपं प्रवर्तमानं च तथैव रूपं सर्वं त्वमेवासि चराचराख्यं न भाति विश्वं त्वदृते च किञ्चित् अस्तीति नास्तीति च भेदनिष्ठं त्वय्यैव भातं सदसत्स्वरूपं ततो भवन्तं कथमोऽपि देव न ज्ञातुर्महद्विपक्वबुद्धि ऋते भवत्पादपरायणं जनं तेना गतास्मा शरणं शरण्यं व्यास उवाच ततो विष्णुः प्रसन्नात्मा उवाच त्रिदिवौकशः तुष्टोमि देवा भद्रं वो युष्मत्स्तोत्रेण साम्प्रतं य इदं पठेद्भक्त्या विजयस्तोत्रमादरात् न तस्य दुर्लभं देवास्त्रिषु लोकेषु किञ्चन गवां सत्सहस्रस्य सम्यक् दत्तस्य यत्फलं तत्फलं समवाप्नोति कीर्तनात् श्रवणान्नरः सर्वकामप्रदं नित्यं देवदेवस्य कीर्तनम् अतः परं महाज्ञानं न भूतं न भविष्यति। श्री महाविष्णुस्तोत्रम् सूत उवाच ते गत्वा देवदेवेशं रमानाथं जगद्गुरुं विष्णुं कमलपत्राक्षं ददृशुः प्रभयान्वितं स्तोत्रेण तुष्टुर्भक्त्या गदगदस्वरसत्कृताः देवा ऊचुः जय विष्णु रमेशाद्य महापुरुषपूर्वज दैत्यारे कामजनक सर्वकामफलप्रदा महावराह गोविन्द महायज्ञस्वरूपका महाविष्णु ध्रुवेशाद्य जगद उत्पत्तिकारणा मत्स्यावतारे वेदानाम् उद्धाराधाररूपका सत्यव्रतधराधीश मत्स्यरूपाय ते नमः जया कोपार दैत्यारे सुरकार्यसमर्पका अमृताप्तिकरेशान कूर्मरूपाय ते नमः जयातिदैत्यनाशार्धम् आदिशूकररूपधृक् मह्योद्धारकृतोद्योग कूलरूपाय ते नमः नारसिंहं वपुः कृत्वा महादैत्यं ददारयः करजैर्वरदृप्ताङ्गं तस्मै श्रीहरये नमः वामनं रूपमास्थाय त्रैलोक्यैश्वर्यमोहितं बलिं सञ्चलयामास तस्मै वामनरूपिणे दुष्टशत्रविनाशाय सहस्रकरशत्रवे रेणुकागर्भजाताय जामदग्न्याय ते नमः दुष्टराक्षसपौलस्य शिरच्छेदपटेयसे श्रीमद्दाशरथे तुभ्यं नमोऽनन्तक्रमाय च कंसदुर्योधनाद्यश्च दैत्यैः पृथिवीशलाञ्छनैः भाराक्रान्तां महिं योषा उञ्जहार महाविभुः धर्मं संस्थापयामास पापं कृत्वा सुदूरतः तस्मै कृष्णाय देवाय नमोऽस्तु बहुधा विभो दुष्टयज्ञविघाताय पशुहिंसानिवृत्तये बौद्धरूपं दधो योऽसौ तस्मै देवाय ते नमः मलेच्छप्रायेऽखिले लोके दुष्टराजन्यपीडिते कल्किरूपं समादध्यौ देवदेवाय ते नमः दशावतारास्ते देव भक्तानां रक्षणाय वै दुष्टदैत्यविघाताय तस्मात् त्वं सर्वदुःखहृत् जय भक्त्यार्दिनाशाय धृतं नारीजलात्मसु रूपं तेन त्वया देव कोऽन्यस्तत्तु दयानिधिः इत्येवं देवदेवेशां
स्तुत्वा श्रीपीतवाससं प्रणेमुर्भक्तिसहिता साष्टाङ्गं विबुधर्षभाः तेषां स्तवं समाकर्ण्य देवः श्रीपुरुषोत्तमः उवाच विबुधान् सर्वान् हर्षयत् श्रीगदाधरः श्रीभगवानुवाच प्रसन्नोऽस्मि स्तवेनाहं देवास्तापं विमुञ्चथा भवतां नाशिष्यामि दुःखं परमदुःसहं वृणुध्वं च वरं मत्तो देवाः परमदुर्लभं ददामि परमप्रीतः स्तवस्यास्य प्रसादतः यः एतत् पठति स्तोत्रं कल्योत्थाय मानवः मयि भक्तिं परां कृत्वा न तं शोकः स्पर्शेत् कदा अलक्ष्मीः कालकर्णी च नाक्रामेतद्गृहं सुरा नोपसर्गा न वेताला न ग्रहा ब्रह्मराक्षसाः न रोगा वातिका पैताः श्लेष्मसम्भव विनस्तथा नाकालमरणं तस्य कदापि न भविष्यति सन्ततिश्चिरकालस्था भोगा सर्वे सुखादयः सम्भविष्यन्ति तन्मर्त्यर्गृहे यः स्तोत्रपाठकः किं पुनर्बहुनोक्तेन स्तोत्रं सर्वार्थसाधकम् एतस्य पठनात् नृणां भुक्ति मुक्ति न दूरतः देवा भवत्सु यद्दुःखं कथ्यतां तदसंशयं नाशयामि न सन्देहश्चात्र कारुणिरेव च एवं श्रीभगवद्वाक्यं श्रुत्वा सर्वे दिवौकशः प्रसन्नमनसः सर्वे पुनरुचुर्वृषा कपिम्।